अभ्यक्ताये ॐ सदसदाकृतये अप्रत्यकरये अप्रहिताहिताये ॐ नियात्रिये यन्त्रवाहिन्ये ॐ हार्धमूर्तये ॐ महामूर्तये अभ्यक्ताये विश्वयोगिन्ये वर्धनाये अन्वर्तङ्गाये निर्विध्याये त्रिवर्गदाये अप्रेमताये अमृतदुतये कूटस्थाये कुलनन्दिनाये ॐ अविघ्रीताये तत्र सिद्धये ॐ योगसिद्धिदाये अम्रेश्वर्ये ॐ विश्वमूर्त्सुतये ॐ तर्वयन्त्ये नित्यतृप्ताये महोद्दिश्ये शब्दाय शब्दसहाय कृतज्ञाय कृतदक्षिणाय त्रिवर्तिने त्रियोगस्थितिये ॐ भूर्भुवस्वरयोजिन्ये अग्रहाये ग्रहाकाये ॐ ॐ अनन्ताभये ॐ सर्वाशितायिन्ये व्योमपदाये कृतदूराये पूर्णकामाये ॐ महेश्वर्ये सुवाच्ये ॐ वाचिकाये सत्यकथनाये ॐ सर्वपापिन्ये लक्ष्यमाणाये ॐ लक्षिताये ॐ जगज्येष्ठाये ॐ शुभावाहाये जगत्प्रतिष्ठाये ॐ भुवनत्रये ॐ गूढप्रभाविन्ये क्रियायोगिमद योग आत्मिकाये ॐ मूर्ताये सहृदाये ॐ महाक्रम क्रमाये ॐ परमधिवे ॐ प्रथमजाये परमात्मिकाये ॐ जगन्निधये आत्मान।